पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरं वन्दे संस्कृतमातरं वन्दे संस्कृतमातरम्। अल्पाहारं करोति वा महोदय? खादति महोदय। पूजाम् अभवत् अल्पाहारं खादति। अस्तु। रामकृष्ण महोदय, भवान् नगरं किम्? नमस्कार महोदय, अहं मणिकोण्डा नगरे वसामि। मणिकोण्डा प्रदेशे वसामि। अस्तु। भाग्यनगरे मणिकोण्डस्य। अहं भाग्यनगरे बालानगरस्य निवासं करोमि। अहं नरसीपट्न निवासं। नमस्कार महोदय। नमस्कार महोदय। मैत्रेय महोदय, अल्पाहारं करोति वा? आम्, अल्पाहारं करोमि। अल्पाहारं करोमि महोदय। गृहकार्यं करोति वा? गृहकार्यं स्वल्पं करोमि, अहं न जानातु। पठन्तु महोदय, मैत्रेय महोदय पठन्तु। अहं पठति। यदा अध्यापकः आगच्छति तदा छात्राः उत्तिष्ठन्ति। इदं प्रथमवाक्यमस्ति। द्वितीयवाक्यं, यदा 5:00 भवति तदा बालकः उत्तिष्ठति। यदा रात्रिः भवति तदा चन्द्रोदयः भवति। यदा अध्यापकः आगच्छति तदा छात्राः उत्तिष्ठन्ति। यदा भवान् गच्छति तदा आगच्छतु। मैत्रेय महोदय, साई मैत्रेय महोदय, प्रथम द्वितीय तृतीय दिन गृहकार्यं पठन्तु संस्कृतस्य।
वदामि पठन्तु दोषम् अस्ति वा पठन्तु सर्वेभ्यो नमस्कारः। नमस्ते महोदय। सर्वेभ्यो नमस्कारः। अद्य अहं नैव क्लिष्टा न च कठिना गीतम् अभ्यासं कृतवती। अहम् अद्य गीतं गायामि। कः गीतं कः गीतं गातुति ఇంకెవరు పాడతారు? अहं गायामि महोदय। अस्तु, धन्यवादः। ह्यः रात्रे अहं ध्वनिमुद्रा 10 दिन संस्कृत संभाषण शिबिरं गुरुजी आनंद कुमार जी का पश्यति 2 पश्यति शृण्वति अद्य नवमं दिनम् अस्ति। अष्टमदिनं गृहकार्यं सर्वेभ्यो महाजनेभ्यो नमस्कारः। नमस्कारः। अद्य तरगति उपस्थित कृत्वा विलम्ब अभवत्। विलम्ब अभवत् वा भवतः तरगते उपस्थितं कृत्वा विलम्ब अभवत् वा? भवत् महोदय। गृहकार्यं भवत्या गृहकार्यं करोति वा? कृतवती वा? गृहकार्यं करोमि महोदय। गृहकार्यं कृतवान्। भवतः
गृहकार्यं कृतवान् वा? अस्तु। धन्यवादः। भवत्याः गृहकार्यं गृहकार्यं करोति। गृहकार्यं कृतवती। भवतः गृहकार्यं कृतवान् वा? आं करोति। कृतवान्। अद्य करोति वा? ह्यः गृहकार्यं कृतवान् वा? अद्य गृहकार्यम् अद्य रात्रि समये करिष्यति। अद्य गृहकार्यम् अद्य रात्रि समये नववादने गृहकार्यं करिष्यामि। गृहकार्यं करिष्यामि। भवतः गृहकार्यं करोति वा? मम एक विज्ञापना ये 10 दिन संस्कृत संभाषण शिबिरं 10 दिन में కానీ మనం ఎవరైనా సంస్కృతంలో ఇంకొకళ్ళు ఎవరితోనైనా మాట్లాడితే తప్ప మనం ఎంత నేర్చుకున్నా మనకి అసలు రాదు. నాకు సంస్కృతం చిన్నప్పటి నుంచి నేను చదవటం నాకు చేతొచ్చు, కానీ ఎవరెవరు మాట్లాడడానికి ఎవరు లేరు కదా, ఎవరితో మాట్లాడతాం? సో అందుకని నాకు మాట్లాడటం చేతకాల. ఇప్పుడు కూడా సేమ్ ప్రాబ్లం వస్తుంది. రామకృష్ణారావు మహోదయ మేడం అందరికీ కూడా, సహోదరులకి అందరికీ నాదొక విజ్ఞాపన ఏంటంటే, ఎప్పుడైనా ఎవరికి కుదిరితే వాళ్ళకి ఒక 5 నిమిషాలు 10 నిమిషాలు ఇంకొకళ్ళతో సంభాషణ చేసినప్పుడు మనకి బాగా ప్రాక్టీస్ అవుతుందని నాదొక విజ్ఞాపన. మీరందరూ కొంచెం దృష్టిలో పెట్టుకోండి. नमस्कारः सर्वेभ्यः। सर्वेभ्यः नमस्कारः। सर्वेभ्यो नमस्कारः। सर्वेभ्यो नमस्कारः। नमस्कारः। सर्वेभ्यो नमस्कारः। नमस्कारः श्यामला महोदय। नमस्कारः अन्नपूर्णा महोदय। कथमस्ति? भवती कथमस्ति? अहं सम्यक् नास्ति, स्वल्पम् अनारोग्यम् अस्ति। किमर्थम्? शैत्यं वा? वेसविकाले ग्रीष्मकालसमये उष्णम् अधिकम् अस्ति वा? हैदराबाद् नगरे अधिकमेव। उष्णं गच्छति वा? नमस्कारः। वैद्यालयं गच्छति वा श्यामला महोदय? सर्वेभ्यो नमस्कारः। नमस्कार मल्लेश्वरी। साई महोदय, भवतः ह्यः गृहकार्यं एवं अष्टमदिनस्य अभ्यासध्वनिमुद्रणं दृष्टवान् वा? दृष्टवान् वा? आं करोति गृहकार्यं। स्वल्पं गृहकार्यं करोमि। स्वल्पं गृहकार्यं न जानातु। ध्वनिमुद्रणं दृष्टवान् वा?
ధ్వనిముద్రణం చూసావా, దృష్టవాన్ వా? ध्वनिमुद्रणं कथम् अस्ति? ह्यः दशदिन समूहे गुरुजी स्थापितवान्। समूहे स्थापितवान्। ह्यः आनन्दकुमार महोदय उक्तवान् समूहे ध्वनिमुद्रणं स्थापितवान्। పర్లేదు, ఓకే. అయితే సారీ, క్షమిత. సమూహే అహం నాస్తి. समूहे ये समूहे 10 दिन शिबिर समूहे अहं न जानामि। अरे 10 दिन समूहे एव गुरुजी ध्वनिमुद्रणं स्थापितवान्। मल्लेश्वरी महोदय, समूहे नास्ति, अहं न जानामि। भवतः अपि समूहे अस्ति। अस्ति। भवतः समूहे अपि अस्ति। भवतः अपि जानाति। न जानामि। पश्यतु। वाट्सएप मध्ये नास्ति। वाट्सएप नास्ति वा? वाट्सएप गणमध्ये अहं नास्ति। ओ जानामि। शनिवासरः क्लोजिंग सेरेमनी का समारोपण दिवस किं कार्यं करोति? समारोपण 10 दिन शिबिर 10 दिन समारोहण समाप्तदिन दिवसः। किं कार्यं करोति? संभाषण कथा वा? कथाभ्यासं करोमि। लिखामि। लिखतु। लिखन्त्वा చింతయామి। లిఖతు మధ్యలో హిందీ వెళ్ళిపోతున్నా. కథ లిఖతు కథ అద్య स्वः परस्वः कार्यक्रमं भवति। कार्यक्रमम् अस्ति। परस्पर संभाषणं करोति और कथ लिखतु। दूरवाणी संभाषणं करोति वा? श्यामला महोदयी, भवतः शुभोदयं। वदतु। गृहकार्यं लिखतु वा? न लिखामि। लिखतु। न लिखामि। क्या लिखतु? यदा तदा। सीनियर्स महोदयी, वदतु। भवान् वदतु। नाम किं? भवत्याः नाम किम्? मम नाम मल्लीश्वरी। सीनियर महोदयी, भवत्याः नाम किम्?
मम नाम अन्नपूर्णा भवत्याः नाम किम् मम नाम शान्तिश्री। धन्यवाद। श्रेय धन्यवाद। भवती कुत्र वसति? अहम् इन्दोर् नगरे वसामि। इंदोर नगर इंदोर नगर मध्य भोपाल प्रदेश। भोपाल भोपाल नगरे समीपे भोपाल समीपे। समीपे समीपे इंदोर नगरे वसामि। आप भवतः इदानीं भवत्याः भाषणं मध्ये मध्ये हिन्दी आगतवती। महोदय भवती आपका वस भवती कति भाषाः जानाति हिंदी जानामि हिंदी जानामि। अद्य जनाः हिंदी भाषण करोति हिंदी भाषा। अहं भोपाल नगरे वसति। तो साई मैत्रे भोपाल नगरे में वसति। अहं जन्मदिनम् उदरे अस्ति। हिन्दी पुनः एकवारं वदतु मैत्रेयी महोदय किं वदति अभि? मैत्री न शृणोमि पुनरेकवारं। डेट मंथ वदतु। अहं मै नम्बर् 16 भवन्तः जन्म तत्र भवति वा? अहं जन्मदिनं भोपाल अस्ति। मै 16/2/2005 जन्मदिनस्य भोपाल अस्ति। जन्मदिने नास्ति जन्म जन्म जननं जननं भोपाल नगरे अस्ति वा साई महोदय? अहं शान्तिश्री महोदय, अहं भोपाल नगरे जन्मदिनं। अत्र कहाँ? अत्र अहं आपका परिवार है ना? आपका परिवार वसति वसामि। अहं परिवार नास्ति। मध्य हिंदी अत्र कुत्र वसति साई महोदय? पुनः वदन्तु महोदय। अत्र कुत्र वसति? कुत्र? अहं हैदराबाद नगरे अस्ति। अस्तु, धन्यवादः। रामकृष्ण महोदय वदतु। अल्पाहार खादामि। ओके, अल्पाहार खादामि। अस्तु पूजां करोमि। अस्तु। अद्य अष्टमदिनस्य गृहकार्यं करोमि। वदतु वदामि वा? वदामि। गीतं गायामि। अभ्यासं कृतवती। अभ्यासं कृतवती। अद्य गायामि। अद गीतं यूट्यूब मध्ये పశ్యవతి నా పశ్యామి లేదు నాకు కనపడలేదు. నాకు అంటే ఏమని నాస్తి ఆనంద మహోదయ समूहे
न स्थापयति నా స్థాపయతి यूट्यूब मध्ये अन्य अन्य मुद्रणं पश्यति అన్యముద్రం పశ్యతి దశదిన సంస్కృత భారతి అస్తి समूहे नास्ति अन्य समूहे नास्ति। अन्य वीडियो मध्ये अस्ति यस अन्यत्र अस्ति अन्यत्र अस्ति నమస్కారः మహోదయ सर्वेभ्यो सर्वेभ्यः मुद्रणं दृष्टवती నమస్కారం మహోదయ नमस्कारः నమస్కారం మహోదయ नमस्कारः नमस्कारः నమస్కారం నమస్కారం మహోదయ अस्तु నమస్కారः మహోదయ समयः मम प्रार्थना विषये समयः